ॐ परमात्मने नमः अथ गीताध्यानश्लोकः ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभा अद्वैतामृतवर्षिणीम् भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्धदामि भगवद्गीते भवद्वेषिणीम् नमोऽस्तु देव्यासविशालबुद्धे पुल्लारविन्धायतपत्र तपत्रनेत्र त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्न पारिजाताय तोत्रवेत्रैकपानये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः सर्वोपनिषदो गावो दोग्धागो सुधीर्भोक्ता दुग्धं गीतामृतं महत वसुदेवसुतं देवं कं सजानूरमर्दनम् देवक्रीपरमानन्दम् कृष्णं वन्दे जगद्गुरुम् भीष्मद्रोणतटा जयध्रतजला गान्धारनीलोत्पला शल्यग्राहवति कृपेण वहनी कर्णेण वेलाकुला अश्वमविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशर्यवचः सरोजममलम् गीतार्थगन्धोत्कटम् नानाख्यानकेसरम् हरिकथासम्बोधनाबोधितं लोके सज्जनषट्पदैरहरहः पे पीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसिनः श्रेयसे मूकं कराति अङ्गुं लङ्यते गिरिम् यत्कृपातमहं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यम् योगिनो यस्यान्तम् न विदुःसुडासुडगना देवाय तस्मै नमः ॐ श्रीकृष्णार्पणमस्तु